अभिवादये अयमहमस्मि तेजप्रकाशः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे अथ प्रमुखवार्ताः। केन्द्रप्रशासनम् आहूतवदस्ति अद्य सर्वदलीयम् उपवेशनं। पश्चिमैशिया सङ्कटे स्यात् रणनीतिपरा चर्चा। प्रधानमन्त्री अवोचत् यत् एतस्मिन् संघर्षकाले भारतदलस्य इव कार्यमिति। प्रधानमन्त्री नरेन्द्र मोदी डोनाल्ड ट्रम्प इत्यनेन संवादात् परं श्रीलङ्कादेशस्य राष्ट्रपतिना अनुरा कुमारा दिसानायके इत्यमुना आलपितवान्। पश्चिमैशिया संघर्षस्थितौ अभवन् चर्चाः। प्रशासनेन प्राकृतिकं वातेन्धनतन्त्रं दृढयितुम् अधिसूचितः नवीनः आदेशः। तीव्रीभूतः स्यात् पीएनजी इत्येतत् परः सम्बन्धपरः विस्तारः। लोकसभायां वित्तविधेयकं 2026 इत्येतस्य अभ्युपगमने स्यात् चर्चा। राज्यसभायां ट्रांसजेंडर इति परलैंगिकं विधेयकम् अथ CAPF विधेयकं च अभ्युपगमयितुं स्यात् चर्चा। पञ्चप्रदेशेषु निर्वाचनप्रचाराभियानं तीव्रीभूतम्। बंगालराज्ये भाजपादलस्य अध्यक्षः नितिन नवीनः दलस्य कार्यकर्तृभिः कुर्यात् संवादम्। केरले राहुल गांधी प्रचाराभियानम् आरभेत। अथ क्रीडावार्तासु छत्तीसगढ़े खेलो इंडिया ट्राइबल गेम्स 2026 इत्येतस्याः प्रतियोगितायाः अद्य स्यादारम्भः। 3,000 क्रीडकाः 7 प्रमुखक्रीडासु स्युः प्रतिभागिनः। अथ वार्ताः विशदयः। पश्चिमैशिया संघर्षस्थितिः विश्वस्य कृते अद्य चिन्ताया विषयः अस्ति। एतस्मिन् गम्भीरकाले भारतदेशः सततं शान्तेः पक्षपाती स्थितः अस्ति। तावत् संयुक्तराज्यामेरिकादेशस्य राष्ट्रपति डोनाल्ड ट्रम्प इत्यसौ प्रधानमन्त्रिणं नरेन्द्रमोदिनं दूरभाषमाध्यमेन आलपितवान्, यस्य सूचनां प्रधानमन्त्री स्वकीये सामाजिके सञ्चारपटले X इत्यत्र प्रकाशितवान्। प्रधानमन्त्री मोदी अवदत् यद् राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यमुना सह दूरभाषमाध्यमेन सञ्जातसंवादे पश्चिमैशिया स्थितौ विस्तारेण चर्चा अभवत्। एतस्मिन् संवादे प्रधानमन्त्रिणा सस्पष्टम् अभिहितं यद् वयं पश्चिमैशिया क्षेत्रे अचिरेण शान्तिविधानस्य पक्षे स्मः। भारतेन स्ट्रेट ऑफ हॉर्मुज़ इत्येतस्य द्वाराणि उद्घटितानि स्थापनाय अस्य सुरक्षायै सुलभतायै च प्रबलतया प्रतिपादनं विहितम्। एतस्मिन् संवादकाले उभाभ्यां देशाभ्यां शान्त्यै स्थिरतायै च विधीयमानप्रयासाः परस्परं कथिताः। अथ तौ परस्परं सम्पर्के स्थित्वा एतस्मिन् प्रकरणे सततं कार्यं कुर्याताम् इति उभयोः एकमतिः अभवत्। प्रधानमन्त्री नरेन्द्र मोदी श्रीलङ्कादेशस्य राष्ट्रपतिना अनुरा कुमारा दिसानायके इत्यमुना सह अपि आलपितवान्। राष्ट्रपतिना अनुरा कुमारा दिसानायके इत्येतेन संवादसञ्जाते पश्चिमैशिया क्षेत्रस्य वर्तमानस्थितौ चर्चाः अभवन्, यत्र वैश्विकोर्जा सुरक्षा प्रभावी व्यवधानेषु विशेषतः ध्यानं प्रदत्तम्। आवाभ्यां भारत श्रीलङ्कोर्जा सहयोगं क्षेत्रीयसुरक्षां च दृढीकरणस्य उद्देश्येन प्रमुखपरियोजनानां प्रगतिः समीक्षिता। प्रतिवेशित्वेन विश्वस्तत्वेन च प्रतिभागित्वेन आवाभ्यां संयुक्तसमाह्वानानां समाधानाय सम्मिल्य कार्यं कर्तुं स्वप्रतिबद्धता भृशं निवेदिता। पश्चिमैशिया संघर्षस्थितौ प्रधानमन्त्री नरेन्द्र मोदी राज्यसभायां स्वसम्बोधने अवदत् यत् एतस्मिन् संकटापन्नकाले प्रशासनम् अत्यन्तं संवेदनशीलतया कार्यं कुर्वदस्ति। असौ देशवासिनः न्यवेदयत् यत् युद्धस्य प्रतिफलं परिवर्तमानपरिस्थितौ अस्माभिः प्रत्येकम् आह्वानाय सन्नद्धैः भाव्यम्। प्रधानमन्त्री लोकसभायां वक्तव्यात् परं पुनः अत्र आश्वासनपूर्णं वचः अवोचत् यत् प्रशासनं जनहितं सर्वोपरि निध्याय अचिरेण कार्यजातं करोति इति। इस युद्ध के दुष्प्रभाव लंबे समय तक रहने की प्रबल आशंका है, लेकिन मैं देशवासियों को भरोसा देता हूं, सरकार सतर्क है, तत्पर है
और पूरी गंभीरता से रणनीति बना रही है, हर निर्णय ले रही है। देश की जनता का हित हमारे लिए सर्वोपरि है। यही हमारी पहचान है, यही हमारी ताकत है। प्रधानमंत्री संकटापदः समाधानाय संवादं कूटनीतिं च अनिवार्यत्वेन दृढतया प्रत्यपादयत्। असौ तत्र अवोचत यत् भारतम् ईरान इजरायेल संयुक्तराज्य अमेरिका देशान् समेत्य सम्बद्धदेशैः अनारतं सम्पर्कं साधयति। प्रधानमंत्री स्ववक्तव्ये एतदपि अवोचत् यत् विगतेषु 11 वर्षेषु विहितप्रयासाः सङ्कटस्य एतस्मिन् समये एव देशस्य कार्याय भवन्ति, अथ समस्तक्षेत्रेषु अन्यदेशाश्रयणं न्यूनीकरणाय निरन्तरं कार्यजातं समाचरितम् अस्ति। बीते 11 वर्षों में 53 लाख मीट्रिक टन से अधिक का स्ट्रेटेजिक पेट्रोलियम रिजर्व भी डेवलप किया गया है और 65 लाख मैट्रिक टन से अधिक के रिजर्व की व्यवस्था पर देश काम कर रहा है। साथ ही बीते दशक में भारत की रिफाइनिंग कैपेसिटी भी अच्छी खासी बढ़ाई गई है। मैं आपके माध्यम से सदन को और देश को ये आश्वासन देना चाहता हूं कि भारत के पास क्रूड ऑयल के पर्याप्त स्टोरेज के और निरंतर सप्लाई की व्यवस्थाएं हैं। प्रधानमंत्री अवदत् यत् पश्चिमैशिया क्षेत्रस्थिति परिणामः वैश्विकार्थव्यवस्थां दीर्घकालं यावत् प्रभावयेत् इति। असौ एतदपि सस्पष्टं निरदिशत् यत् अस्य सङ्कटस्य कारणेन भारतीयार्थव्यवस्थायां दुष्प्रभावः न भवतु इति प्रशासनम् एतदपि सुनिश्चितं करोति। प्रधानमंत्री युद्धप्रभावितक्षेत्रेषु निवसतां भारतीयानां सुरक्षां सुनिश्चेतुं प्रशासनस्य प्राथमिकताम् अकथयत्। असौ राज्यप्रशासनेभ्यः न्यवेदयत् यत् तैः सङ्कटं पश्यद्भिः भारतदलस्य इव भावनया पदक्षेपाः स्वीकार्याः इति। पश्चिमैशिया क्षेत्रे जायमाने सङ्कटे केन्द्रप्रशासनम् अद्य सायं 5 वादने सर्वदलीयम् उपवेशनम् आहूतवदस्ति। उपवेशने एतस्मिन् पश्चिमैशिया सङ्कटे रणनीतिपरा चर्चा स्यात्। उपवेशने तावत् रक्षामंत्री राजनाथ सिंह अथ विदेशमंत्री डॉक्टर एस जयशंकर उपस्थितौ भवेताम्। इतः पूर्वं संसदि प्रधानमंत्री उक्तवान् यत् एतस्मिन् सङ्कटकाले भारतदलस्य इव कार्यं विधातव्यम्। संसदः अर्थसङ्कल्पनासत्रस्य द्वितीयं चरणं प्रचलति। तावल्लोकसभायाम् अद्य विधायिकार्याणाम् अन्तर्गतं वित्तमन्त्रिपदासीना निर्मला सीतारमणवर्या ऐषमः वित्तविधेयके प्रस्तावम् उपस्थापयेत्, अथ विधेयकम् एतत् पारितुम् अभ्युपगमयितुं प्रस्तावमपि स्थापयेत्। तत्रैव उच्चसदने अर्थात् राज्यसभायाम् अपि अद्य विधायिकार्याणि सूचीबद्धानि सन्ति। तत्र गृहमन्त्री अमितशाहः ऐषमः केन्द्रीय सशस्त्र आरक्षिबलसम्बद्धं सामान्य प्रशासन विधेयकम् अनुमत्यर्थं प्रस्तूयात्। तत्रैव सामाजिक न्यायाधिकारिता मन्त्री डॉक्टर वीरेन्द्र कुमारः ऐषमः उभयलिङ्गी व्यक्ति अधिकार संरक्षण परं संशोधन विधेयकं प्रस्तूयात् इति। देहल्याः विधानसभायां मुख्यमन्त्रिपदासीना रेखा गुप्ता इत्येषा विगतदिने देहल्याः अर्थसङ्कल्पनापत्रं प्रस्तुतवती। एतस्मिन् अवसरे अनया कथितं यत् अस्माभिः देहल्याः आवश्यकताः अवगम्य विशेषतः प्रयासाः विहिताः सन्ति। ऐषमः देहल्याः अर्थसङ्कल्पनापत्रं ग्रीन बजट इत्येतस्य अन्तर्गतं प्रस्तुतमस्ति। अस्माभिः योजनाः ग्रीन लेन्स इत्येतेन दृष्टाः। अत्रावधौ असौ अकथयत् यत् देहल्याः विधायकेभ्यः स्वक्षेत्रे विकासकार्याणि कर्तुं 5 कोटि रूप्यकाणि लभेरनिति। पश्चिमैशिया क्षेत्रे जायमाने संघर्ष मध्ये रक्षामंत्री डॉक्टर राजनाथ सिंह उच्चस्तरीय उपवेशनं समाहूतवान्। संजातोपवेशने एतस्मिन् पश्चिमैशिया स्थितिषु चर्चा व्यापादिता। रक्षामंत्री राजनाथ सिंह अचिरादेव वैश्विक क्षेत्रीय प्रसंगेषु सुरक्षा घटनानाम् अथ भारतस्य रक्षा सज्जतानां समीक्षार्थम् एतस्य उपवेशनस्य अध्यक्षतां कृतवान्। उच्चस्तरीयोपवेशने रक्षा सचिवेन साकं रक्षा प्रमुखः जनरल अनिल चौहानः भागं गृहीतवान्। एतेन सममेव त्रयाणां सेनानां प्रमुखाः DRDO इत्यस्य अध्यक्षः डॉक्टर समीर कामतः अथ अन्ये च जनाः समुपस्थिताः अभवन्।
विगतदिने लोकसभायां कृषकाणां द्विगुणित आय सम्बद्धस्य प्रश्नस्य प्रत्युत्तरे केन्द्रीय कृषक कल्याण मन्त्री शिवराज सिंह चौहानः निरूपितवान् यत् कृषकाणाम् आयः द्विगुणितः नैव प्रत्युत इतोपि अधिकः सञ्जातः। एतदतिरिच्य असौ कथितवान् यत् मोदी प्रशासनेन कृषकेभ्यः सेचनव्यवस्था अथ विद्युद्व्यवस्था समीचीना कृता अस्ति। कृषकेभ्यः वित्तसौविध्यं नैकानि गुणानि यावत् संवर्धितानि सन्ति इति। मैं भारत का कृषि मंत्री शिवराज सिंह चौहान कह रहा हूं, कई किसानों की आय दुगनी हुई है और केवल दुगनी नहीं माननीय अध्यक्ष महोदय, मैं जिम्मेदारी के साथ कह रहा हूं, केवल दुगनी नहीं, कई किसानों की तिगनी भी हुई है, कई की चौगनी भी हुई है और कई की 8-8 गुनी भी हुई है। हमने बजट बढ़ा के 19,306 करोड़ से इनके समय के किया 1,30,000 करोड़ से ज्यादा और एग्रीकल्चर और एलाइड सेक्टर का सबका मिला लें तो 5 लाख करोड़ से ज्यादा बजट किया है। पश्चिम बंगालस्य विधानसभा निर्वाचनस्य सज्जतार्थम् अद्य प्रचाराभियानं तत्र गतः भाजपादलस्य राष्ट्रियाध्यक्षः नितिननवीनः राज्ये एतस्मिन् प्रातःकाले अद्य दक्षिणेश्वर कालीमन्दिरे दर्शनं प्रकृत्य पूजनं च विधाय कुर्यात्। तदनु असौ साल्ट लेक इति स्थिते प्रदेशकार्यालये निर्वाचनप्रबन्धनसमित्याः अथ विभिन्नानां दलानां वरिष्ठनेतृभिश्च साकम् उपवेशनानि कुर्यात् इति। भाजपादलस्य राष्ट्रियाध्यक्षः नितिननवीनः पश्चिमबङ्गालराज्यस्य द्विदिवसीययात्रावधौ वन्दे मातरम् इति गीतम् अगायत। एकस्य च पुस्तकस्य लोकार्पणं विहितवान्। ततः असौ आगामि विधानसभा निर्वाचनस्य सज्जताः लक्ष्यीकृत्य उपवेशने सम्मिलितः। अवधेयमस्ति एतस्मिन् उपवेशने भाजपादलस्य वरिष्ठनेतारः कार्यकर्तारश्च निर्वाचनरणनीतिविषये चर्चाम् अकुर्वन् अथ आगामि निर्वाचनाय दलस्य कार्यप्रदर्शनं सुदृढं कर्तुं कार्यप्रणालीं च व्यचारयन्। अथ क्रीडावार्तासु छत्तीसगढ़े खेलो इंडिया ट्राइबल गेम्स 2026 इत्येतस्याः प्रतियोगितायाः अद्य शुभारम्भः भवतु। तावत् 3,000-क्रीडकाः तत्र 7 प्रमुखक्रीडासु प्रतिभागिताम् आचरेरन्। अथ इदानीं वार्तासंस्करणमिदं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह वयं पुनरुपस्थास्यामः। तावत् मङ्गलं भूयात्।